करे। ॐ करचरणकृतं वा कायजं कर्मजं वा श्रवणनेजं वा मानसं वा पराधं वेदमवेदं वा सर्वमेतत्क्षमस्व। श्री महादेव शंभो भोलेनाथ भगवान की। आइए उत्तर पूजन करेंगे। भगवान भोलेनाथ को शुद्ध जल से स्नान कराएं। ओम शुद्धबालः सर्वशुद्धबालो मणिबालस्याश्विनः श्वेतः श्वेताक्षो। शुद्धोदक स्नानं समर्पयामि। भगवान भोलेनाथ को वस्त्र पहनाइएगा। ओम युवा सुवासा परवीर्यादासो श्रेयानो विरायमानः नन्दीरासः शिवाय नमो नमः। वस्त्रं समर्पयामि। यज्ञोपवीतं भगवान भोलेनाथ को जनेऊ पहनाएंगे। वस्त्र धारण कराने के पश्चात ये पानी बदल के ला दें बाबा, क्या हो गया? ओम यज्ञोपवीतं। लाइव। यज्ञोपवीतं शिवाय नमो नमः। यज्ञोपवीतं समर्पयामि। एकाचमनी जल छोड़िएगा। जलाचमनीयं समर्पयामि। भगवान भोलेनाथ को चंदन लगाएं। सभी गणों को चंदन लगाएं। भस्म का लेपन करें। ओम तां गंधर्वाय बृहस्पति वामो सोमो राजा सांब सदाशिवाय नमो नमः। चन्दगन्धनानुलेपनम् भस्मानुलेपनं मां त्रायुखञ्जमग्नेः कश्यपसुत्राय ब्रह्माजुदेवे सुत्रायुखं सन्नो अक्षत चढ़ाइएगा। सांब सदाशिवाय नमः। अलंकरणार्थे अक्षतान् समर्पयामि। पुष्प, दुर्वा, बेलपत्र भगवान भोलेनाथ को अर्पित करेंगे। 11 अक्षत जो आपने 11 अक्षत रखे हैं, वो 11 अक्षत भगवान भोलेनाथ को समर्पित करेंगे और भगवान शिव से अपने मन का भाव कहकर समर्पित करेंगे। श्री शिवाय नमस्तुभ्यं। ओम क्षण्यमेव दध्यवप्रिया लोकदोषोदसमानवो विनाशयामि। अनेक का पुष्प समर्पित करेंगे बाबा देवादिदेव महादेव से अपने मन का भाव कहे। ओम प्रदेहि। बेलपत्री भगवान देवादिदेव महादेव को अपने मन का भाव कहे समर्पित करें। ओम नमो ब्रह्मणे च कवचने च नमो परमणे च मनोदने। शमी पत्र बाबा देवादिदेव महादेव को बड़े भावों से समर्पित करें। ओम सन्नो देवी नमः भवन्तु वीरय नमो नमः। पुष्पं समर्पयामि। पुष्पमाल्यायां दुर्वाङ्कुरान् बिल्वपत्राणं शमीपत्राणं समर्पयामि। भगवान भोलेनाथ को दुर्वा चढ़ाए। ओम कांडात् कांडात् करोरन्ते करुणः पुरकस्वरीर्वाणो दुर्वे नाना परिमल द्रव्यम अबीर गुलाल भगवान भोलेनाथ को अर्पित करेंगे। ओम एव भोगैः भजे जीवाहं जाया हे च परिवारमानः शरणं स्वावयुनानुवान् सांब सदाशिवाय नमो नमः। नाना परिमल द्रव्यं समर्पयामि। नाना परिमल द्रव्यान्तेन सुगंधि द्रव्य भगवान भोलेनाथ को इत्र अर्पित करें। ओम त्र्यंबकं यजामहे सुगंधिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् सांब सदाशिवाय नमः। सुगंधि द्रव्यं समर्पयामि। भगवान भोलेनाथ को धूप दीप का दृश्य बताएंगे। ओम धूरसि धूर धूर्वन्तं धूर्वतं योष्मा धूर्वतितं धूर्वयं वयं धूर्वामः देवानामशिवनितमं गौतमं ऋषितमं धूपयाघ्रापयामि। प्रत्यक्षकं दीपकं दर्शयामि। हस्तौ प्रक्षालनं, हाथ धो लीजिएगा। भगवान भोलेनाथ को भोग लगाएं। ओम नाभ्याया शीतलं रक्षकं विष्णोदेवो समोदराभो मृदसः सदाशिवाय नमः। नैवेद्यं समर्पयामि। ग्रासमुद्रा बताइएगा। प्राणाय, ओम अपानाय, ओम व्यानाय, ओम समानाय, ओम उदानाय। जलाचमनीयं। आचमनी करिएगा। भगवान भोलेनाथ को 5 बार जल पिलाएं। ओम ब्रह्मणे नमः मध्ये पानीयमत्रापोष्णम प्रक्षालनम प्रक्षालनम आचमनीयम जलम समर्पयामि। अपने दोनों हाथों की अनामिका अंगुली में चंदन लगा करके भगवान भोलेनाथ को अर्पित करेंगे। ओम सिंचन्ति परिगृह्णन्ति सिंचन्ति पुरन्ति सुराय नमः शाम सदा शिवाय नमः करोत् वर्धकम चंदनम समर्पयामि। भगवान भोलेनाथ को फल अर्पित कर दीजिएगा। जाहा फल निर्जाय फलामुखाजा सुमणिः बृहस्पति प्रदोषासानो वज्रत्वकं शाम सदा शिवाय नमः ऋतुफलं समर्पयामि। लौंग इलायची पान भगवान भोलेनाथ को अर्पित करें। ओम तत्पुरुषेण हविषा शाम सदा शिवाय नमः तांबूलं समर्पयामि। द्रव्य दक्षिणा चढ़ाइएगा भगवान भोलेनाथ को। ओम जलस्थं चतुरादानं जलपूर्णं चाश्रक्षिणाः तन्नगरणेश्वरमणः शाम सदा शिवाय नमो नमः। हिरण्येति व्यवहार प्रचलतेन साधुवन्यासे दक्षिणायां समर्पयामि। अक्षत पुष्प ले लीजिएगा हाथ में। भगवान भोलेनाथ देवादिदेव महादेव से क्षमा प्रार्थना करें। हे भगवान भोलेनाथ, आज हमने पुरुषोत्तम मास की पावन शिवरात्रि पर्व में सायंकालीन वेला प्रदोषकालीन वेला में आपका अभिषेक पूजन अर्चन किया। इसमें किसी भी प्रकार से कोई कमियां रही हो, त्रुटियां हुई हो, गलतियां हुई हो, उन्हें क्षमा करें। हमें आशीर्वाद प्रदान करें। घर में परिवार में सुख शांति समृद्धि प्रदान करें। ऐसे सुंदर भाव से क्षमा प्रार्थना करिएगा। ओम कर चरण कृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा अपराधं विहितमविहितं वा सर्वमेतत्क्षमस्व। जय जय करुणाब्धे श्री महादेव शंभो। शाम्ब सदा शिवाय नमः। प्रार्थना पूर्वक अनंत कोटि फल प्राप्त्यर्थम नमस्कारान् समर्पयामि। एक आचमनी जल छोड़ेंगे। ओम अनेन कृतेन साम्ब सदा शिव रुद्र देवता पूजन प्रियतां नमः। बोलो भोलेनाथ भगवान की। हर हर श्री शिवाय नमस्तुभ्यम्। आरती का दीपक प्रज्वलित करें। एक दीपक तो आपने लगा कर रखा है, एक दीपक आरती का प्रज्वलित करेंगे। अपने स्थान पर खड़े होंगे सभी लोग। भगवान देवाधिदेव महादेव की पुरुषोत्तम मास अधिक मास के पवित्र अवसर पर इस पवित्र शिवरात्रि महोत्सव के पूजन में आरती करेंगे और बड़े भाव से बाबा भोलेनाथ को रिझाएंगे। अपना दीपक प्रज्वलित कर ले गए। जलाचमनी करिएगा। एक फूल में गंधाक्षत लगा करके थाली में चढ़ाए। ओम जले ज्वाला थले ज्वाला ज्वाला पर्वत मस्तके त्रैलोक्य व्यापिनी ज्वाला ज्वाला देवी ज्वाला मालिन्ये नमः। सर्वोपचारार्थे जलगंधाक्षत पुष्पाणं समर्पयामि। सभी लोग बड़े भाव से प्रेम से भगवान भोलेनाथ की आरती गाएंगे। ओम चंद्रमा मनसो जात चक्षो दोषो मुखादनिरजायत। भोले भज शिव ओंकारा, ब्रह्मा विष्णु सदा शिव, भोले भोलेनाथ महाशिव, हरे राम निराला। ओम हरे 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 महादेव। एकानने चतुरानने पंचानने राजे, भोले पंचानने राजे, हंसासने गरुड़ासन, हंसासने गरुड़ासन, बस वाहन साजे। ओम हरे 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 महादेव। दो भुज चार चतुरे भुज, दस भुज अति सोहे, बोले दस भुज अति सोहे, तीनों रूप निरखता, भोले जी का रूप निरखता, त्रिभुवन जन मोहे। ओ हरे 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 महादेव। अक्षमाला वनमाला। भोले भोले घर अंदर लेके रखा। श्वेतांबर पीतांबर कालांबर अंगे भोले बालांबर अंगे सनकादिक गरुड़ादिक रजकादिक ब्रह्मादिक भूतादिक संगे ओम हरे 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 महादेव हरे के कमंडल जगत कुल दरताना भोले जगत कुल दरताना जग करता जग हरता जग करता जग हरता जग पालन करता ओम हरे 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 महादेव ब्रह्मा विष्णु सदा शिव जानत अविवेका भोले जानत अविवेका प्रणय अक्षर के माते ओम अक्षर के माते ये तीनों एका ओम हरे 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 महादेव काशी में विश्वनाथ विराजे नंदी ब्रह्मचारी भोले नंदी ब्रह्मचारी नित्य उठ दर्शन पावत रुचि रुचि भोग लगावत महिमा दीवानी ओम हरे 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 महादेव त्रिगुणी समीज ज्ञान जो कोई नर गावे भोले जो कोई नर गावे कहत शिवानंद स्वामी जपत हर हर स्वामी सुख संपत्ति पावे ओम हरे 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 महादेव जय शिव ओंकार भोले भज शिव ओंकार भोले पार्वती का प्यारा भोले ऊपर जगदारा भोले होड़े जगचारा भोले बाग पियने वाला भोले तीन नयन वाला भोले एक नयन वाला भोले भक्तन प्रतिपाला भोले मैं को यम कैसा ब्रह्मा विष्णु सदा शिव भोले भोलेनाथ महाशिव हरे राम दाना ओम हरे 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 महादेव कर्पूरे गौरव करुणावतार संसार सार मुखे ध्यान सदा वसंत वृंदे भवं भवानी सहितं नमामि अच्युतं केशवं राम नारायणं कृष्णं पुत्रं वासुदेवं सीतां मातरं गोपिकावत्सलं जानकी नायकं श्रीरामचन्द्रं हरे राम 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 हरे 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 कृष्ण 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 हरे हरे राम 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 हरे हरे कृष्ण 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 हरे हरे। भोलेनाथ भगवान की जलाचमनी कर दीजिएगा। थाली नीचे रख दे। जलाचमनी करने के पश्चात हाथ धो करके अक्षत पुष्प ले लीजिएगा। ओम जलेन शीतलीकरणं पुष्पै देवाय मंत्रपुष्पांजलं हरिः ओम जन्तेन जन्मय जन्त देवास्तानि धर्माणि प्रथमान्यासन्ना महिमानः सजन्ति यत्र पूर्वे शान्त्याः सन्ति देवाः। ॐ राजाधिराजाय प्रसह्यसाहिने नमो वयं वैश्रवणाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वैश्रवणो ददातु कुबेराय वैश्रवणाय महाराजाय नमः। ॐ स्वस्ति साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेष्ठ्यं। राज्यं महाराज्यमाधिपत्यमयं समन्तपर्यायै शात सार्वभौमः सर्वायुभ्यन्तात् पराधात् पृथिव्यै समुद्रपर्यन्ताय एकराणिते तदब्धे शशिलोको मृगितो मरुतः परिवेष्टारो मरुतस्यावसङ्ग्रही आवीक्षितस्य कामप्रे विश्वे देवा सवासन इति। ॐ विश्वतश्चक्षुरन्त विश्वतो मुखो विश्वतो नवति सम्पदत्रय्या वा भूमे जनयन्देव एकः। हरिः ॐ एकदन्ताय विद्महे वक्रतुण्डाय धीमहि। हरिः ॐ गणयम्बिकायै च विद्महे कर्मसिद्धै च धीमहि। हरिः ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि। ॐ नानासुगन्धपुष्पाणि यथा कालोद्भवानि च ग्रहाण परमेश्वर सुजसि सुमंगल सुमन लिए भोले भक्त खड़े तेरे द्वार। पुष्पांजलि अर्पण करे प्रभु आप करो स्वीकार। शाम सदा रुद्र देवताभ्यो चरण कमलेषु क्षमा पूर्वक वेदोक्त मंत्र पुष्पांजलि समर्पयामि। अपने स्थान पर आदि परिक्रमा कर ले। ओम यानि कानि च पापानि जन्मान्तरकृतानि च तानि सर्वाणि नश्यन्ति। तसं कोण करेल? रोज बरोबर तुम्हाला गावात जायची कहाणी याद नाही आता।